भवान्निगदीक्षापरिमितब्रह्मोत्सवाङ्गत्वेन अद्य सप्तमदिवसे प्रातःकालहवनाङ्गम् श्रीसुदर्शनजगहवनाख्यं कर्म करिष्ये। సమాచారం గారు వెళ్ళిపోండి అక్కడ పని చేసి रंगेश विज्ञप्तिकरामयस्य चकारचक्रे च नुतिं निवृत्तये समाश्रये हंवरपूर्णीयः संपूर्णनारायणनामकं मुनिम् सौदर्शिन्युज्जिहानादिशिविदिशिविरस्तुत्य सावित्रमर्चिः बाह्याबाह्यान्धकारक्षतजगदगदङ्कारभूम्नास्पदाम्ना दोःखड्यो दोरगर्जत्विबुधरिपुवधूत्कण्ठवैकल्यकल्या ज्वालाजाज्वल्यमाना वितरतु भवतां भीप्सया भीप्सितानि। ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रतन्त्र औषधात्रयस्त्राणि संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्तेज्वालापर्यताय सर्वदिक्षोभणहराय ब्रह्मणे परं ज्योतिषे ॐ ब्रह्म सहस्रारहं फट् स्वाहा। सौदर्शिन्युज्जिहानादिशिविदिशिरस्कृत्य सावित्रमर्चिः बाह्याबाह्यान्धकारक्षतजगदगदङ्कारभूम्नास्पदाम्ना दोःखड्यो दोरगर्जत्विबुधरिपुवधूत्कण्ठवैकल्यकल्या ज्वालाजाज्वल्यमाना वितरतु भवतां भीप्सया भीप्सितानि। ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रतन्त्र औषध अस्त्रशस्त्राणि संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्तेज्वालापर्यताय सर्वदिक्षोभणहराय हुं फट् ब्रह्मणे परं ज्योतिषे ॐ ब्रह्म सहस्रारहं फट् स्वाहा। यज्ञातं मयूखैर्नभसि दिनकृतः प्राप्तसेवं प्रभाभिः भूमौ सौमेरवीभिर्दिविवरिवसितं दीप्तिभिर्देवधाम्नाम् भूयस्यै भूतये स्फुरतु सकलदिग्भ्रान्तसान्द्रस्फुलिङ्गम् शात्रं जाग्रत्प्रतापं त्रिभुवनविजयव्यग्रमुग्रं महस्तत्। ॐ श्रीं ह्रीं सहस्रारहं फट् स्वाहा। पूर्णे पूरैः सुधानां सुमहतिलसतः सोमबिम्बालवाले बाहाशाखावरुद्धक्षितिगगनदिवश्चक्रराजध्रुवस्य ज्योतिश्चद्मा प्रवाळप्रकटितसुमनः सम्पदुत्तं सलक्ष्मीं पुष्णन्नासामुखेषु प्रतिशतु भवतां सप्रकर्षं प्रहर्षम्। ॐ ब्रह्म सहस्रारहं फट् स्वाहा। आरादारात् सहस्रात् विसरति विमतक्षेपदक्षाद्यदक्षात् नाभेर्भास्वत्सनाभेर्निजविभव परिच्छिन्न भूमेश्च नेमेः आम्नायैरेककण्ठैः स्तुतमहिममहो माधवी यस्य हेतेः तद्वो दिक्ष्वेधमानं चतसृषु चतुरः पुष्यतात् पूरुषार्धान्। ॐ ब्रह्म सहस्रारहं फट् स्वाहा। श्यामं धाम प्रसृत्या क्वचन भगवतः क्वापि बभ्रुप्रकृत्या शुभ्रं शेषस्य भासा क्वचन मणिरुचा क्वापि तस्यैव रक्तम् नीलं श्रीनेत्रकान्त्या क्वचिदपि मिथुनस्याधिपस्येव चित्रां व्यातन्वानं पितानश्रियमुपचिनुताच्छर्मवश्चक्रभानम्। ॐ ब्रह्म सहस्रारहं फट् स्वाहा। संत्युन्मेषमुच्छोषितपरमः शोभास्पतः कैटभारेः इन्धे
या जगद्वन्दनीया बन्धुकच्छाय बन्धुच्छविघटित घनच्छेदमेदस्मिनी सा राधाङ्गीरश्मि भङ्गी प्रणुदतु भवतां प्रत्यहोत्थानमेनः ॐ रं सहस्रारहं वट्स्वाहा साम्यं धूम्या प्रवृद्ध्या प्रकटयति नभस्तारका जालकानि स्फौलिङ्गीं यान्ति कान्तिं दिशति यदुदये मेरुरङ्गानशङ्का अग्निर्मग्नार्चिरैक्यं भजति दिननिशावल्लभौ दुर्लभाभौ ज्वालावर्ताविवस्तः प्रहरणपतिजं धामवस्तद्धिनोतु ॐ रं सहस्रारहं वट्स्वाहा दिव्योमचक्रे विकजनवजपासन्निकासे सकाशं स्वर्भानुर्भानुरेष स्फुटमिति कलयन् आगतो वेगतोऽस्य निष्टप्तो यैर्निवृत्तो विधुमिव सहसा स्प्रष्टुमद्यापि नेष्टे घर्मांशुं ते घटन्ताम् अहितविहितये भानवो भास्वरावः ॐ रं सहस्रारहं वट्स्वाहा एवं हेमाद्रितुङ्गं मृदुभुजशिखरं बिभ्रतीं मध्यदेशे नाभिद्वीपाभिराम परविपिनवतीं शेषशीर्षासनस्थां नेमिं पर्याय भूमिं दिनकरकिरणादृष्टसीमः परीत्य प्रीत्यैवश्चक्रवालाचल इव विलसन् अस्तु दिव्यास्त्ररश्मिः ॐ रं सहस्रारहं वट्स्वाहा एकं लोकस्य चक्षुर्विविधमुपनुदत्कर्म नम्रत्रिनेत्रं दात्रर्धानां चतुर्णां गमयदरिगणं पञ्चतां षड्गुणाढ्यं सप्तार्चिस्सोधिताष्टापद नवकिरणश्रेणिरध्यद्दशाशं पर्यस्यात्पश्यताङ्गावयवपरिभृढ ज्योतिरीति सहस्रम् ॐ रं सहस्रारहं वट्स्वाहा षण्डे यच्छिखण्डे निबिडयति नभक्रोडमर्कोटदिव्याम् अभ्यस्य प्रौढतामग्लपितवपुरपो बिभ्रतीरभ्रपङ्क्तिः धत्ते सुष्यत्सुधोत्सो विधुरपमधुरः क्षौद्रकोशस्य साम्यम् रक्षन्त्वस्त्रप्रभोस्ते रचितसुचरितव्युष्टयो घृष्टयो वः ॐ रं सहस्रारहं वट्स्वाहा पद्मौघो दीर्घिकाम्भस्य वलिधरितटे गैरिकाम्बुप्रपातः सिन्धूरं कुञ्जराणां दिशि दिशि गगने सान्ध्यमेघप्रबन्धः पारावारे प्रमाणो वनभुवि च तथा प्रेक्ष्यमाणः प्रमुग्धैः साधिष्ठं वः प्रमोदं जनयतु दनुजद्वेषिण स्त्वैषरासिः ॐ रं सहस्रारहं वट्स्वाहा भानो भानोत्वदीया स्फुरति कुमुदिनी मित्रते पुत्रतेजः तारास्तारादधीरोऽस्म्यनलन भवता स्वैरमैरं मदार्चिः शंसं तीर्थं नभस्ता यदुदय समये चक्रराजांशवस्ते युष्माकं प्रौढताप प्रभव भवगदापक्रमाय क्रमन्त ॐ रं सहस्रारहं वट्स्वाहा कर्णेषु दूर्वाङ्कुरमरिसुदृशामक्षिषु स्वर्वधूनां पीत्वा जाम्भश्चरन्त्यः सवृषमनुगता वल्लभेनादिमेना गावो वश्चक्रभक्तुः परममृतरसं प्रसृतानां दुहानाः वृद्धिं स्वालोकलुप्तः त्रिभुवनतमसः सानुबन्धां ददन्ताम् ॐ रं सहस्रारहं वट्स्वाहा सेनां मघोनो महतिरणमुखे लम्भयन्तीः उत्से ओष्टालुदोष्णां प्रथमनिमिषद मावलीर्यावलीढे विश्वं विश्वम्बराढ्यं रथपदधिपतेर्लीलया पालयन्ती वृद्धिः सारीभितीनां वृजिनमनुजनुर्मार्जय त्वार्जितं ॐ रं सहस्रारहं
వంశాస్తి స్ఫోట శబ్దం ప్రకటయతి పటూంత్యావహంత్యట్టహాసాన్ భాసావస్యందనాంగ ప్రభు సముదయిని స్పందత చింతితాయ ఓం రం సహస్రారహం పట్స్వాహా ఏవైరాసేవ్యమానో ధనుజఘట సుభుజా దండతత్పోష్పతప్తైః ఆశారోధోతిలంఘి లుఠదుడు పటలి లక్ష్యడింటీరపిండః రింఖజ్వాలాతరంగ త్రుటిధరిపుతరు ప్రాతపాతోగ్రమార్గః శాక్రో వస్సోచిరోగస్య మయతు దురితాపన్న వందావవన్నిం ఓం రం సహస్రారహం పట్స్వాహా ఆమ్యంతి సంశ్రితానాం భ్రమసమనకరీచ్ఛన్న సూర్యప్రకాశ సూర్యాలోకానురూప రిపుహృదయ తమస్కారిణి నిస్తమస్క ధారా సంపాదినీ చ ప్రకటిత దహనాదిప్తిరస్త్రేసి తుర్వః చిత్రా భద్రాయ విద్రావిత విమత జనా జాయత ఆయతాయ ఓం రం సహస్రారహం పట్స్వాహా వన్యేవ కాశీదవసికి జటిల జ్యోతిషా ఏన దాహం కృత్యా కృత్యా విలిల్యే శలభసులభయ యత్ర చిత్ర ప్రభావే రుద్రోద్యద్రేర్దుహిత్రాత్ సహ గహన గుహాప్యద్భయాదభ్యయాసీత్ దిశ్యాద్విశ్వార్చితో వః ససుభమునిభృతం సౌరిహేతి ప్రతాపః ఓం రం సహస్రారహం పట్స్వాహా బింబాదుదారాం నయన హిమజలం మార్జయన్ నిర్జరీణాం అజ్ఞానధ్వాంతమూర్ఛ కరజని రజని భంజనం యన్నితాధ్వా న్యకుర్వాణో గ్రహాణాం స్ఫురణముపహరన్నర్చిష పావకీయాః చక్రే శార్క ప్రకాశో దిశతు దశ దిశో వ్యస్నువానం యశో వః ఓం రం సహస్రారహం పట్స్వాహా యస్య స్వర్గధామ్నామపి ధనుజనుషాం విగ్రహం నిగ్రహీతుం దాతుం సద్యో బలానాం శ్రియమతిశయనీం పత్రభంగానువృత్యా యోక్తుం దేదీప్యతేయ యుగపద విపురో భూతిమయ్యా ప్రకృత్యా సావోనుద్యాత విద్యాం ద్యుతిరమృతరసస్యందిని స్యాందనాంగి ఓం రం సహస్రారహం పట్స్వాహా దాహం దాహం సపత్నాన్ సమరభువిల సద్భస్మన వర్త్మనాయాన్ క్రమ్యాద ప్రేత భూతాద్యభిలషిత పుషా ప్రీత కాపాలికేన కంకాళైకాలధౌతం గిరిమివ కరుతే యస్వకీర్తేర్విహర్తుం దృష్టిః సాందృష్టికం వః సకలముపనయత్వాయుధాగ్రేసరస్య ఓం రం సహస్రారహం పట్స్వాహా ధానాం దానవానాం సభసిత నిజయైరస్తిభిః సర్వశుభ్రాం పృథ్వీం కృత్వా విభూయో నవరుధిరఝరి కౌతుకం కౌణపేభ్యః పూర్వాణం బాష్పపూరైః కుజతటఘుసృణక్షాళనైః తద్వధూనాం పాపం పాపక్ష్యమానం శమయతు భవతాం అస్త్రరాజస్య తేజః ఓం రం సహస్రారహం పట్స్వాహా మాగాన్మోషం లలాటానల ఇతి మదనద్వేషిణా ధ్యాయతే వా స్రష్ట్రా ప్రోన్నిద్రవాసాంబుజదళ పటల ప్లోషముత్పశ్యతే వా వజ్రాగ్నిర్మాస్మనాశం వ్రజదితి చకితేనేవ శక్రేణ బద్ధైః స్తోత్రైరస్త్రైస్వరస్యద్యతు దురితశతం ద్యోతమానాద్యుతిర్వః ఓం రం సహస్రారహం పట్స్వాహా ఓం శ్రీం హ్రీం హ్రీం కృష్ణాయ గోవిందాయ గోపీజనవల్లభాయ పరాయ పరమపురుషాయ పరమాత్మనే పరకర్మ మంత్ర యంత్ర తంత్ర ఔషధ అస్త్ర శస్త్రాణి సంహర సంహర మృత్యోర్మోచయ మోచయ ఓం నమో భగవతే మహాసుదర్శనాయ దీప్తే జ్వాలాపరియుతాయ సర్వదిక్షోమణహరాయ హుం ఫట్ బ్రహ్మణే
परं ज्योतिषे ॐ रं सहस्रारहं फट् स्वाहा शस्त्रास्त्रं शात्रवाणां शलभकुलमिवज्ज्वालया लेलिहाना घोषैः स्वैः क्षोभयन्ति विघटित भगवद्योगनिद्रां समुद्रान् व्यूढोरप्रौढचारत्रुडितपटुरटङ्कीक सक्षुण्णदैत्या नेमिः सौदर्शिनीवः श्रियमतिशयनीं दाशताब्दम् ॐ रं सहस्रारहं फट् स्वाहा चक्रस्य तारा गणगणकर्पितदिद्योददिद्युप्रचारा पारावाराङ्कुपूरक्वधनपि शुनितोत्ताल पातालयात्रा गोत्राद्विस्फोटशब्दं प्रकटितवसुधामण्डली चण्डयाना पन्थानं वः प्रदिश्यात् प्रशमनकुशलापात्मनाम् आत्मनीनम् ॐ रं सहस्रारहं फट् स्वाहा यात्रातलोका प्रकटितवरुणत्रा समुद्रे समुद्रे सत्पा सत्पा सहोष्णाकृतसकरुदकस्पन्ददाना ददाना हानिं हानिन्दितानां जगति परिषदां दानवीनां नवीनां चक्रे चक्रे सनेमिः सममुपहरतात् सप्रभाव प्रभावः ॐ रं सहस्रारहं फट् स्वाहा मित्रान्निधक्षौ प्रविशति बलिनो धाम निस्सीमधाम्नि ग्रस्तापस्तापशीर्णैः प्रगुणितसिगतो मौक्तिकैः सौक्तिकैः राशिर्वारामपारां प्रकटयति पुनर्वैरिदाराश्रुपूरैः वृद्धिं निर्याति निर्यापयतु स दुरितानि अस्त्रराजप्रधिर्वः ॐ रं सहस्रारहं फट् स्वाहा क्ष्यातौल्येन कद्रूतनयफणमणीं कल्यदीपस्य युञ्जन् पाताळान्तः प्रपाति निखिलमपि तमस्वेन धाम्ना निगीर्य दैतेयप्रेयसीनां मम निहृदि हतप्रेयसां भूयसां यः चक्रक्रियाग्रदेशो दहतु विलसितं बह्वसां वह्वसां वः ॐ रं सहस्रारहं फट् स्वाहा नाम्बोधस्य भूषात्कृतनयननयव्याहतिर्वार्गवस्य प्राप्ता मावेदयन्ती प्रतिभटसुदृशाम् उद्भटां बाष्पवृष्टिम् निष्तप्ताष्टापदश्रीः समममरचमो गर्जितैरुज्जिहाना कीर्तिं वक्केतकीभिः प्रथयतु सदृशी चञ्चला चक्रधाराः ॐ रं सहस्रारहं फट् स्वाहा प्राणां वेधनीं यः परिणतिमखिलश्लाघनीयां दधानः क्षुण्णां नक्षत्रमालां दिशि दिशि विकिरन् विद्युतातुल्यकक्ष्यः निर्याणेनोत्कटेन प्रकटयति नवं दानवारि प्रकर्षम् चक्राधीशस्य भद्रो वसयतु भवतां सप्रधिश्चित्तवृत्तिम् ॐ रं सहस्रारहं फट् स्वाहा नागौगश्यत्रुजत्रुत्रुटनविघटितस्कन्धनीरन्ध्रनिर्यन्नव्यग्रव्यास्याव्यग्रसनरसज्ज्वाल जिह्वालवह्निम् यं दृष्ट्वा साम्युगीनं पुनरपि विदधत्याशिषो वीर्यवृद्ध्यै गीर्वाणानिर्वृणाना वितरतु सजयं विष्णुहेति प्रथिर्वः ॐ रं सहस्रारहं फट् स्वाहा धन्वाध्वन्यस्य धारा सलिलमिव धनं दुर्गतस्येव दृष्टिः जात्यन्धस्येव पङ्गोः पदविहृतिरिव प्रीणनी प्रेमभाजा पत्युर्माया क्रियायां प्रकटपरिणतिर्विस्मरक्षा क्षमायां माया मायाविनीं वः त्रुटयतु महतीने विरस्त्रे स्वरस्य ॐ रं सहस्रारहं फट् स्वाहा प्राणं याविष्टपानां वितरति च यया कल्प्यते कामपूर्तिः न स्थातुं यत्पुरस्तात् प्रभवति कलयापि ओषधीनामधीशः उन्मेष
वः प्रदेयात् न्यकृत्य द्योतमाना त्रिपुरहरदृशं नेमिरस्त्रे स्वरस्य ॐ रं सहस्रारं वत् स्वाहा क्षत्रक्षोदभूतिप्रकरविकिरणस्वेतिता शावकाशा जीर्णैः पर्णैरिवद्या जलधरपटलैः चूर्णितैरूर्णुवाना वर्तमाना नेमिर्वात्येव चाक्री प्रणुदतु भवतां संहतं पापतूलम् ॐ रं सहस्रारं वत् स्वाहा नेपथ्यसाटीमिव जलदघटां जिष्णुकोदण्डचित्रां तारापुञ्जं प्रसूनाञ्जलिमिव विपुले व्योमरङ्गे विकीर्य निर्वेदक्लानि चिन्ता प्रभृति परवशानन्तरा दानवेन्द्रान् नृत्यन्नानालयाढ्यं नटैव तनुतां शर्म चक्रप्रधिर्वः ॐ रं सहस्रारं वत् स्वाहा प्रौढताप प्रतिभट विभवा वित्तधारा सृजन्ति गर्जन्ति चित्क्रियाभिज्वलदनलसिखोद्दाम सौदामनीका अव्याक्रम्यात् वधूटि नयन जलभरैर्दिक्षु नव्यान् अनाव्यान् पुष्यन्ति सिन्धुपूरान् रथचरणपतेः नेमि कादम्बिनीवः ॐ रं सहस्रारं वत् स्वाहा दोहं दानवानामज समज विपालभ्य जाज्वल्यमाने वह्नावह्नाय जुह्वत्रिदश परिषदे स्वस्वभागप्रदायी स्तोत्रैर्ब्रह्मादिगीतैः मुखरपरिसरं श्लाघ्य शस्त्रप्रयोगं प्राप्तः सङ्ग्रामसत्रं प्रधिरसुररिपोः प्रार्थितं प्रस्नुतां वः ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रतन्त्र औषध अस्त्रशस्त्राणि संवर संहर मृत्योर्मोचय मोचय ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालावरयुताय सर्वदिक्षो मनहराय कुम्फट्ब्रह्मणे परं ज्योतिषे ॐ रं सहस्रारं वत् स्वाहा पातालातकल्पान्यसुरपरिषदा माहवप्रार्थिनीनाम् अध्वानध्वामबोधक्षपणजनतमक्षेप दीपोपमानी त्रैलोक्यानारभारोद्वारतः मणिस्तम्भ सम्पत्सखानि त्रायन्तामिन्ति मायां विपदि सपदिवोराणि सौदर्शनानि ॐ रं सहस्रारं वत् स्वाहा जालप्रमाणस्तवकिरशिरसो नाभिमावालयन्त्यः सिक्तारक्ताम्बुपूरैः सकलितवपुषो शास्त्रवाणीकिनीनां चक्राक्रीडप्ररूढा भुजगशय भुजोपघ्ननिघ्न प्रचाराः पुष्यन्त्यः कीर्तिपुष्पाण्यलकनकलताः प्रीत एव प्रधन्ताम् ॐ रं सहस्रारं वत् स्वाहा बालाजालाब्धिमुद्रं क्षितिवलयमिवा बिभ्रति नेमिचक्रं नागेन्द्रस्येव नाभेः फणपरिषदिव प्रौढरत्नप्रकाश दत्ताम्बोदिव्यहेतेर्मतिमरविदतिख्यात साहस्रसङ्ख्या सङ्ख्यावत्सङ्गचित्तश्रवण हरगुणस्यन्ति सन्दर्भगर्भा ॐ रं सहस्रारं वत् स्वाहा उपक्रमाणां बहुविध विमतक्षोदसम्मोदितानां सेवायै देवतानां दनुजकुलरिपो पिण्डिकाद्यङ्गभाजा तत्तद्धामान्तसीमा विभजन विधये मानदण्डायमाना भूमानं भूयसां बोधिषतु दशशती भास्वराणाम् अराणाम् ॐ रं सहस्रारं वत् स्वाहा कल्लोलमाला निबिड परिसरां नेमि वेलां दधाने पूर्वेणाक्रान्त मध्ये भुवनमयः विर्भो
रथपद जलधावेधमानै स्फुलिङ्गैः भद्रं वो विद्रुमाणां श्रियमरविततिर्विस्तृणानां विधत्ता ॐ रं सहस्रारहं पट्स्वाहा स्वीरस्वैरभग्नप्रतिभटरुधिरासारधारावसेकान् एकान्तस्मेरपद्मप्रकरसहचरच्छायया प्राप्यनाभ्या मुक्तानीवाङ्कुराणि स्फुरदनलसिकादर्शितप्राक्प्रवालानि अव्याघातेन भव्यं प्रददतु भवतां दिव्यहेतेन राणि ॐ रं सहस्रारहं पट्स्वाहा मण्डली वध्रुवगणगहने वाडवस्येव वह्नेः ज्वालावृद्धिर्माब्धौ प्रभयसि तमसि प्रातरर्कप्रभेव चक्रे यादानवानां हयकरटिघटा सङ्कटे या घटीति राज्यं सावः प्रदेयात् पदमरपरिषत् पद्मनाभायुधस्य ॐ रं सहस्रारहं पट्स्वाहा दैत्यप्रतापातपसमुपचितात् त्रायमाणं त्रिलोकीं लोलैर्ज्वालाकलापैः प्रकटयदभितश्चीनमट्टाञ्चलानि छत्राकारं जलाक इव कनकघृतात् सौरितोर्दण्डलग्नं भूयासुर्भूषयन्त्यो रथचरणमरस्फूर्तयः कीर्तयेवः ॐ रं सहस्रारहं पट्स्वाहा शालानिखातां सहनसमुचितां वैरिलक्ष्मीवशानां सम्यग्वारी कृतानां समनुविदधति काञ्चनालामपङ्क्तिं राज्याचप्राज्यदैत्यव्रजविजयमहोत्तम्भितानां भुजानां तुल्या चक्रारमाला तुलयतु भवतां तूलवच्छत्रुलोकम् ॐ रं सहस्रारहं पट्स्वाहा चक्रवाला त्रिशैव विदतां पिण्डिका चण्डदीप्तेः दीप्ता दीपा इवाराग्गहनरणतमीगाहिनः पूरुषस्य जाने रेखायितानां रथचरणमये शत्रुसौण्डीर्यहेम्नां रेखा प्रत्यग्रलग्ना इव भुवनमरश्रेणयः प्रीणयन्तु ॐ रं सहस्रारहं पट्स्वाहा कीर्तैरर्चिः प्ररोहैर्दलवति विद्रुते बाहुनालेन विष्णोः उद्यत्प्रद्योतनाभं प्रधयति परुषं कर्णिकावर्णिकायां चूडालम्बेन मौलिं कलयति कमले चक्रनाम्नोपलक्ष्ये लक्ष्मीं स्फारामराणि प्रतिविदधतु वः केसरश्रीकराणि ॐ रं सहस्रारहं पट्स्वाहा स्यन्दैरमन्दैः कलुषितविपुषो निर्जराम्भप्रपातान् अर्चिष्मत्या स्वमूर्त्या रथचरणगिरेर्नेमि नाभीतटस्य व्याकुर्वाणारपङ्क्तिर्वितरतु विभुतां विस्तृतिं वित्तकोटीं कोटी नक्षत्रपीठी कटककरिघटा चामरस्रक्मिणीं वः ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रतन्त्र औषध अस्त्रशस्त्राणि संवरसंहर मृत्योर्मोचय मोचय ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालावर्युताय सर्वदिक्षोभणहराय हुं फट् ब्रह्मणे परं ज्योतिषे ॐ रं सहस्रारहं पट्स्वाहा ऐक्येन द्वादशानामसि शिरमहसां दर्शयन्ती प्रवृत्तिं दत्तस्वर्लोकलक्ष्म्यास्तिलकैव मुखे पद्मरागद्रवीण देयाद्दैते यदर्पक्षतिकरणरणप्रीडितां भोजनाभिः नाभिर्नाभित्वमुर्व्या सुरपतिविभवः स्पर्शि सौदर्शिनीवः ॐ रं सहस्रारहं पट्स्वाहा तस्यामे सदाङ्गक्षितिभृतितरलैरुत्तरङ्गे तुरङ्गैः त्वन्वन्मातङ्गनक्वे कुपितपटमुगच्छाय मुग्धप्रमाणे
हस्तोकं प्रस्तुवाना प्रतिभट जलधौ पाटवं बाणवस्य श्रेयो मत्संविधत्तां श्रितदुरितहरा श्रीधरास्तस्य नाभिः ॐ रं सहस्रारहं वक्ष्वाहा चूडालकालानलजलदसमाडम्बरा साम्परायं यासा भासाद्यमाद्यत्सुरभटसुभुज स्फोटकोलाहलाढ्यं दैत्यान्यं सहन्ति विरचयति यशो भूतिशुभ्रां धरित्रीं सामश्चक्रस्य नक्रस्य संरुदितगजत्रायिणी नाभिरम्या ॐ रं सहस्रारहं वक्ष्वाहा सान्ध्यमर्तिर्विदलितवपुषः प्रत्यनीकस्य रक्तैः स्पायन् नक्षत्रराशिं दिशि दिशि कणजः कीकसैः कीर्यमाणैः नागौकं पक्ष्मलाक्षि नवमदहसितच्छायया चन्द्रपादान् राधाङ्गी विस्तृणाना रचयतु कुशलं पिण्डिकायामिनी ॐ रं सहस्रारहं वक्ष्वाहा निःसृताया भुजधरणिधरा घाटतः कैटभारेः आशाकूलङ्कषद्धे रहितबलमहाम्भोधि मासादयन्त्या चक्रज्वालापगायाश्चलदरलहरि मालिकारन्तुरायाः बिभ्रत्यावत्तभावं भ्रमयतु भुवने पिण्डिकावः प्रशस्तिम् ॐ रं सहस्रारहं वक्ष्वाहा कृत्वाहवाग्रे प्रतिभट विजयोपार्जितां वीरलक्ष्मीम् आनीतायास्ततोऽस्यास्पदविधमसुरद्वेषिण पूरुषेण प्रासादं वासहेतोः विरचितमरुणैरश्मिभिः सूचयन्ति नाभिर्वो निर्मिमीता रथचरणपते निर्वृतिं निर्विघाता ॐ रं सहस्रारहं वक्ष्वाहा पाण्डुगण्डैररिवति मुखैः पिण्डिका कृष्णहेतेः उच्छण्डा सुप्रमर्षैरुपहसतिलकैः रुक्तसौण्डीर्यचर्या वित्रग्रामाधिपत्यद्रुहिण मदमशीदूषिताक्ष क्षमाभृत् सेवा हेवाकपाटम् शमयतु भवतां कर्म शर्मं प्रतीपम् ॐ रं सहस्रारहं वक्ष्वाहान्नतिं या प्रथयति कमलं यातिरोभाव्यभाति स्रष्टुसृष्टेर्दवीयः कुवलयमहितं या विभक्ति स्वरूपं भूम्ना स्वेनान्तरिक्षं कवलयति च या सा विचित्रा विधत्तां दैतेयानातिनाभिः द्रविणपतिपदद्रोहिणीं सम्पदं वह ॐ रं सहस्रारहं वक्ष्वाहा वाङ्गैश्चतुर्भिः सरसि सुमनसां द्योतमानस्वरूपा बाष्पन्तस्तामुरारेणभिमतमखिलं श्रीनिव स्पर्शयन्ती दुर्गे भोग्राकृतिर्या त्रिभुवनजननस्थेम संहारधुर्या मर्यादालङ्घनं वः क्षपयतु महती हेतिवर्यस्य नाभिः ॐ रं सहस्रारहं वक्ष्वाहा सन्तानजाभिर्मधुरमधुरसस्यन्तसन्दोहनीभिः पाटीरैः प्रौढचन्द्र तपजय सुषमा लोपनैर्लेपनैश्च धूपैः कालागरूणामपि सुरसुदृशो विस्रमज्जासु यस्य गन्धं रुन्धन्ति सावश्चिरमसुरभितो नाभिरव्यालभव्या ॐ रं सहस्रारहं वक्ष्वाहा संहत्य दग्ध्वा प्रतिजनिजनितं प्रौढसंसारमन्या दूराद्भन्यान् महति विनतभिर्धामनि स्थापयन्ती विश्रान्तिं शाश्वतीं या नयति रमयतां चक्रराजस्य नाभिः संयन्मो मुह्यमान त्रिदशरिपुरजा साक्षिणी साक्षिणी वः ॐ रं सहस्रारहं वक्ष्वाहा ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्
मृत्योर्मोदय मोदय ॐ नमो भगवते महादर्शनाय दीप्ते ज्वालाभर्युताय सर्वदिक्षोपनहराय हुं फट् ब्रह्मणे परञ्ज्योतिषे ॐ रङ्गहस्तारहं फट् स्वाहा नाम शब्दं श्रुतिपथकटुकं देवनक्रीडलेषु स्वर्वैरिस्वैरवत्यो भयविमदधियः कातरन्यस्तचाराः मन्दाक्षं यान्त्यमन्दं प्रतियुवतिमुखैर्दर्शितोत्प्राततत्पैः अक्षं सौदर्शनं तच्छपयतु भवतां ये धवानां धनाय ॐ रङ्गहस्तारहं फट् स्वाहा स्कन्धं विशीर्ण प्रसव परिकरं वृत्तपत्रोपमर्धम् सम्यक् वर्षासु दर्शासु रखग परिषत्पीतरक्तोदकासु अक्षं रक्षस्तरूणाम् अशनिवदशनैः प्रापतन् मूर्ध्नि मूर्ध्नि स्तादस्त्राधीशितुर्वः तपकित यदशेर्वेषिणां श्लोषणाय ॐ रङ्गहस्तारहं फट् स्वाहा संग्रामसत्रे महति कृतवतो दीप्तिभिः संहताभिः जिह्वाले सप्तजिह्वे धनुजकुलः विर्जुह्वतो नेमिजुह्वा वैकुण्ठास्त्रस्य कुण्डं महदिव विलसत्पिण्डिका वेदि मध्ये दिस्यां दिव्यर्धिदेश्यं पदमिह भवताम् अक्षतोन्मेषमक्षम् ॐ रङ्गहस्तारहं फट् स्वाहा रद्रिशृङ्गाद्दनुज विजयिन स्पष्टदानोद्यमानां शत्रुस्तम्भे रमाणां शिरसि निपतितः स्रस्तमुक्तास्थिपुञ्जे रक्तैरभ्यक्तमूर्तेर्विदलन गलितैर्व्यक्तवीरायुतद्धेः हर्यक्षस्यारिभङ्गं जनयतु जगदामीडितं क्रीडितं वः ॐ रङ्गहस्तारहं फट् स्वाहा पद्मरागं कटकमिव धृतं बाहुना यन्मुरारेः दीप्तान् रश्मीन् दधानं नयनमिमयदुत्तारकं विष्टपस्य चक्रे शाट्रस्य यद्वा परिधिरविददैत्यहत्यामिवद्राट् अक्षं पक्षे पतित्वा परिघटयतु वः तद्धनिष्ठां प्रतिष्ठा ॐ रङ्गहस्तारहं फट् स्वाहा प्राक्रोडदंष्ट्राहतिदलितहिरण्याक्षवक्षकवाटप्रादुर्भूतप्रभूतक्षतजसमुदितारुण्य मुद्रं समुद्रम् उन्मीलक्किं सुकाभैः उपहसदमितैरं सुभिः संशयग्निम् अक्षं चक्रस्य धत्ताम् अघसदशमनं दासुषीं सेमुषीं वः ॐ रङ्गहस्तारहं फट् स्वाहा उल्लासप्रदं यज्जनयति जगति मेधमानप्रबोधा यस्य छाया समानालसति परिसरे रोहिणी तारकाग्र्या नानाहेत्युन्नतत्वं प्रकटयति च यत्प्राप्तकृष्णप्रयाणं त्रेधा भिन्नस्य धाम्ना समुदय इव तत्पातु वश्चाक्रमक्षम् ॐ रङ्गहस्तारहं फट् स्वाहा पद्मरागद्रवसमनुषमैः शोभमानावकाशम् प्रत्यग्राशोकरागप्रतिभटवपुषा भूषितं पूरुषेण अन्तस्वच्छन्दमग्नोद्धित भृगुतनयं क्षत्रियाणां हतानाम् आरब्धं शोणितौघैः सर इव भवतो दिव्यहेत्यक्षमव्या ॐ रङ्गहस्तारहं फट् स्वाहा इन्द्रियाणां कृतविषयमहाकाननक्रीडनानां सृष्टं चक्रे स्वरेण ग्रहणधिषणया वारिवद्वारणानां गम्भीरं यत्र गत्तं कमपि कृतधियो मन्वते यत्प्रदेयात् अस्थूलां संविदम्बः त्रिजगदभिमतस्थूल लक्षं तदक्षम् ॐ रङ्गहस्तारहं फट् स्वाहा प्राणादीन् संनियम्य प्रणहितमनसां योगिनामन्तरङ्गे तुङ्गं सङ्कोच्य रूपं विरचितदहराकाश
वीणात्तद्भूर्भुवस्वस्त्रयवरिवसितं पुष्कराक्षायुधाक्षम् ॐ रं सहस्रारहं वत्स्वाहा धाम्नेत्रेण धाम्ना चरणनकमुवाबद्धवासस्य मध्ये चक्राध्यक्षस्य बिभ्रत् परिहसित जपा पुष्पकोशान् प्रकाशात् शुभ्रैरभ्रैरदभ्रैः शरदितदयितो व्योम विभ्राजमानम् प्रातस्त्यादित्यरोचिस्ततमिव भवतः पातुराधाङ्गपक्षम् ॐ रं सहस्रारहं वत्स्वाहा वाङ्मृडान्यो विदधति भजनं शक्तयो यस्य दिक्षु प्राहव्यूहं यदाद्यं प्रथममपि गुणं भारति पाञ्चरात्री घोरां शान्तां च मूर्तिं प्रधयति परुषः प्रार्थनः प्रार्थनाभिः भक्तानां यस्य मध्ये दिशतु तदनघाम् अक्षमध्यक्षतां ॐ रं सहस्रारहं वत्स्वाहा षट्पक्षेण रक्षत्क्षतममरगणं लक्ष्य वैलक्ष्यमाजौ लक्ष्मीमक्षीयमाणां बलमधनभुजे वज्रशिक्षानपेक्षे निक्षिप्य क्षिप्रमध्यक्षयति जगति यद्दक्षतां दिव्यहेतेः अक्षामामक्षमां तत्क्षपयतु भवताम् अक्षदिल्लक्ष्यमक्षम् ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रतन्त्र औषध अस्त्रयत्राणि संहर मृत्योर्मोदय मोदय ॐ नमो भगवते महामुदर्शनाय दीप्ते ज्वालावरयुताय सर्वदिक्षोमणहराय हुं पद्ब्रह्मणे वरं ज्योतिषे ॐ रं सहस्रारहं वत्स्वाहा मौलिस्त्रिनयनवदन षोडशोत्तुङ्गबाहुः प्रत्यालीढेन तिष्ठन् प्रणवजधराधार षट्कोणवर्ती निक्षिप्ते निस्सीमेन स्वधाम्ना निखिलमपि जगत्क्षेमवन्निर्मिमाणः भूयात् सौदर्शनो वः प्रतिभट परुषः पूरुषः पौरुषाय ॐ रं सहस्रारहं वत्स्वाहा पौराणि तीयं प्रदयति महितं प्रेक्षणं कैटभारेः शक्तिर्यस्येषु तमुष्ट्रा नखपरशु मुखव्यापिनि तद्विभूत्या कर्तुं यत्तत्त्वबोधो ननिशितमतिभिर्नारदाद्यैश्च शक्यः दैवीं वो मानुषीं च क्षिपदु सविपदं दुस्तराम् अस्त्रराजः ॐ रं सहस्रारहं वत्स्वाहा ूढस्तारालवाले रुचिरदलजयस्यामलैः शस्त्रजालैः ज्वालाभिः सप्रवाहं प्रकटितकुसुमो बद्धसङ्गैः स्फुलिङ्गैः प्राप्तानां पादमूलं प्रकृतिमधुरया छायया तापहृद्वः दत्तामुद्दो प्रकाण्डः फलमभिरक्षितं विष्णुसङ्कल्पवृक्षः ॐ रं सहस्रारहं वत्स्वाहा नामैरं मदानां निजयविमतिरस्थायिनां द्वादशानां मार्तण्डानां समूढं महैव बहुळ रत्नभासानुबद्धिम् अर्चिस्सङ्घातमेकीकृत विमसिखिनां माणवाग्रेसराणां शङ्खन्ते यस्य रूपं स भवतु भवतां तेजसे चक्रराजः ॐ रं सहस्रारहं वत्स्वाहा पश्याक्षमद्यद्भ्रकुटितमकुटं कुण्डलिस्पष्टदंष्ट्रं चण्डास्त्रैर्बाहुदण्डैः लसदनलसमक्षौम लक्ष्योरुकाण्डं प्रत्यालीढस्तपादं प्रधयतु भवतां पालनं व्यग्रमग्रे चक्रे शोकालकाले ऋतभट विकटाटोपलोपाय रूपम् ॐ रं सहस्रारहं वत्स्वाहा कुन्तं कृपाणं परशुभुतमहौ वङ्कुशं दण्डशक्ति शङ्खं कोदण्डपाशौ हलमुसलगदा वज्रशूलांश्च हेतीन् दोर्भि
దదరదులబలస్తంభితారాది దర్పైః వ్యూహస్తేజోభిమాని నరక విజయినో జృంభతాం సంపదేవః. ఓం బ్రం సహస్రారహం వక్ష్వాహా గీతం కేశేరిపోరప్యసృజిరథపథే సంశ్రితే వ్యుత్కటాక్షం చంద్రాధక్కారి యంత్రే వపుషి చ దలనే మండలే చ స్వరాంకం హస్తే భక్తే చ హేతిస్తవకిత మసమం లోచనే మోచనే చ స్తాదస్తోకాయధామ్నే సురవర పరిషత్ సేవితం దైవతం వః. ఓం బ్రం సహస్రారహం వక్ష్వాహా కారైస్వచారైర్మిత సకల జగజ్జాగరూక ప్రతాపః మంత్రం తంత్రానురూపం మనసి కలయతో మానయన్నాత్మగుహ్యాన్ పంచాంగ స్ఫూర్తి నిర్వర్తిత విపు విజయోధామ షణ్ణాం గుణానాం లక్ష్మీం రాజాసనస్థో వితరతు భవతాం పూరుషశ్చక్రవర్తి. ఓం బ్రం సహస్రారహం వక్ష్వాహా భ్రమాళాన్యరవివరలుఢచంద్రచండశ్చ్యుతీని జ్వాలాజాలావలీఢస్ఫుటగుడుపటలి పాండుదిగ్మండలాని చక్రాంతాక్రాంత చక్రాచలచలితమహి చక్రవాలాత్తశేషాణి అస్త్రగ్రామాగ్రస్య ప్రదదతు భవతాం ప్రార్థితం ప్రస్థితాని. ఓం బ్రం సహస్రారహం వక్ష్వాహా త్యక్తాత్మశీలం శృణిరణుపఘృణి పట్టి స్పష్ట సాధః శక్తిశాలీన శక్తి కులిచమకుశలం కుంఠధార కుఠారః దండశ్చండత్వశూన్యో భవతి తను ధనుర్యత్పురస్తాత్ సమస్తాత్ గ్రస్తాశేషాస్త్రగర్వో రథచరణపతి కర్మణేశార్మణాయ. ఓం బ్రం సహస్రారహం వక్ష్వాహా జానేయ బృందం క్షుభితరధగణం సన్నసాన్నాహ్యయూధం క్ష్వేలా సంరంభహేలా కలకల విగలత్పూర్వగీర్వాణగర్వం కుర్వాణః సాంపరాయం రథచరణపతిస్థేయసీం త్వః ప్రశస్తిం దుగ్ధాం దుగ్ధాబ్ధివాసం భయ వివశశునాసీర ఆసీరవర్తి. ఓం బ్రం సహస్రారహం వక్ష్వాహా ఓం శాలిమాలి ప్రహరణ రభసోత్తానితే వైనతేయే విద్రా ప్రయుక్త ప్రధనము విపరావర్త మానేన భక్త్రా నిర్జిత్య ప్రత్యనీకం నిరవధిక జరద్ధాస్తికాశ్వి యరధ్యం పద్యం విశ్వస్య దాశ్వ ప్రథయతు భవతో హేతి రింద్రాప్యస్య. ఓం శ్రీం హ్రీం క్లీం కృష్ణాయ గోవిందాయ గోపీజనవల్లభాయ పరాయ పరమపురుషాయ పరమాత్మనే పరకర్మ మంత్ర యంత్ర తంత్ర ఔషధ అస్త్ర శస్త్రాణి సంహర సంహర మృత్యోర్మోచయ మోచయ. ఓం నమో భగవతే మహాసుదర్శనాయ దీప్తే జ్వాలావర్యుతాయ సర్వదిక్షోభణహరాయ కుంఫట్ బ్రహ్మణే పరం జ్యోతిషే. ఓం బ్రం సహస్రారహం వక్ష్వాహా జ్ఞానందశూన్యే గలతి గణపతౌ వ్యాకులే బాహులే చండే చాకిత్య కుంఠే ప్రమద పరిషది ప్రాప్తవత్యాం ప్రమాదం ఉచ్ఛిద్యాగౌ బలిష్టం బలిజభుజవనం యోదగా వాలిభిక్షోః భిక్షాం తత్ప్రాణరూపాం సభవత కుశలం కృష్ణేతి క్షిణోతు. ఓం బ్రం సహస్రారహం వక్ష్వాహా భ్యక్తముక్త ఫలరుణితల సద్వీచి వృద్ధౌ మహాబ్ధౌ సంధ్యా సంబద్ధతార జలధర శబల కాశనీకాశకాంతౌ గంభీరారంభమంభశ్చర మసురకులం వేద విఘ్నం వినిఘ్నం నిర్విఘ్నం వప్రసూత జ్ఞపగత విపదం సంపదం చక్రరాజః. ఓం బ్రం సహస్రారహం వక్ష్వాహా విప్లోష చైద్యక్షపణధరణి జధ్వంస సూర్యాభిధాన గ్రాహద్వేధాత్మమాలి
यदीयाः देयाद्वैतेयवैरी ससकल भुवनश्लाघनीयां श्रियं वः ॐ रं सहस्रारहं वट्स्वाहा वर्णान् विवृण्वन् विरचित भुवनानुग्रहान् विग्रहाण्यः चक्रे स्पष्टा सुमृष्टा सुरवरतरुणी कण्ठकस्तूरिकेषु आतारादर्णमाला वदिषु वसति यः पूरुषो वत्सवध्यात् व्यद्धैरुद्धूतसत्त्वै उपहितमबहिर्ध्वान्त मध्वान्तवर्ती ॐ रं सहस्रारहं वट्स्वाहा त्रिंशत् प्रभृति मृदुभुजस्फूर्तिभिर्मूर्तिभेदैः कालाद्ये चक्रशक्ये प्रकटित विभव पञ्चकृत्यानुरूपम् अर्धानामर्धितानाम् अहरहरखिलं निर्विलम्बैर्विलम्बैः कुर्वाणो भक्तवर्गम् कुशलिनमवतारायुध ग्रामणीर्वः ॐ रं सहस्रारहं वट्स्वाहा रन्नैः सरोजैरपि कपिशगुणैः षड्भिरुद्भिन्नशोभे श्रीवाणी पूर्विकाभिः ददति विकसितः शक्तिभिः केशवादीन् तारान्ते भूपुरागौ रथचरणगदा शार्ङ्गखड्गान्तिदासे यन्त्रे तन्त्रोदितेव स्फुरतु कृतपदं लक्ष्मी सखस्य ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्र यन्त्र तन्त्र औषध अस्त्र शस्त्राणि संवर संहर मृत्योर्मोचय मोचय ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालामर्युताय सर्वदिक्षोभनहराय हुं फट् ब्रह्मणे परं ज्योतिषे ॐ रं सहस्रारहं फट् स्वाहा मुष्ट्राकान्त्या कडारे कपटकिटितनो कैटभारे रथस्तात् ऊर्ध्वं हासेन विद्धे नरहरिवपुषो मण्डले वासवीये प्राक्प्रत्यक्साञ्जसान्द्रच्छविभरभरिते व्योम्नि विद्यो समानः दैतेयोत्पादशंसि रविरिवरः यत्वस्त्रराजोरुजम्बः ॐ रं सहस्रारहं फट् स्वाहा क्वापि स्थितोऽपि त्रिभुवनविततश्चन्द्रधामा विरूक्षः सूक्ष्मच्छायोऽपि कृष्णाकृतिरनलमयोऽपि आश्रितत्राणकारी नाराधारोऽपि दीप्ता दिनकररुचिराप्युल्लसत्तारकश्रीः चक्रेशश्चित्रभूमा वितरतु विमतत्रासनं शासनं वः ॐ रं सहस्रारहं फट् स्वाहा क्रस्तवस्ते सह दहनकलां कालते यं न कालः किं वो रक्षांसि रक्षा तव फलत्रिपदे यादसां पादसेवा वायो मृत्योऽसि भक्तुः यजधमदमदं सेव्यतां त्र्यम्बकेति प्राहुर्यद्यन्त्रपाला सदनुज विजयी हन्तु तन्त्राणुतां वः ॐ रं सहस्रारहं फट् स्वाहा चक्रे प्रथममनुसकस्तेरपत्रारविन्दे बिम्बं बन्धे स्त्रिकोणं वहति जयजयाद्यष्टशक्तौ निषण्णा शोकं वो शोकमूले पदसविदलसद्भीम भीमाक्ष भीमा पुंसो दिव्यास्त्रधामा पुरुषः रमयी मूर्तिरस्य त्वपूर्वा ॐ रं सहस्रारहं फट् स्वाहा आश्चाद्याशोकपुष्पप्रकरणिपतितैः प्राप्तरागं परागैः सन्ध्यारोचिः सगन्धैः स्वपरसधरं प्रेक्ष्यतारानुषक्तम् पद्मानाबद्धकोशानिव सुरनिव हैरञ्जलीन् कल्प्यमानान् चक्राधीशोऽभिनन्दन् प्रतिशतु सदृशीमुत्तमश्लोकतां वः ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्र यन्त्र तन्त्र औषध अस्त्र यस्त्राणि संवर संहर मृत्योर्मोचय मोचय ॐ नमो भगवते महा
फट् ब्रह्मणे वरं ज्योतिषे ॐ ब्रह्महत्रारहं फट् स्वाहा शोकस्य वेदस्य च विहितपदं प्राप्तशाखस्य मूले चक्रैरस्त्रैस्तदाद्यैः अपि महितचतुर्भिश्चतुर्बाहुदण्डम् आसीनं भासमानं स्थितमपि भयतस्त्रायत तत्त्वमेकं पश्चात् पूर्वप्रभागे स्फुटतरहरिता मानुषं जानुषात्मः ॐ ब्रह्महत्रारहं फट् स्वाहा दत्तप्रयाणे उषितदिशितृसित्यक्तसारे शरीरे मत्यां व्यामोहपत्यां सतमसि मनसि व्याहते व्याहृते च चक्रान्तर्वर्ति मृत्युप्रतिभयमुभयाकारचित्रं पवित्रं तेजस्तत्तिष्ठतां मन्त्रिदशकुलधनं तीक्ष्णं श्रम् ॐ ब्रह्महत्रारहं फट् स्वाहा विन्यस्य भारं विजयिनि जगतां जङ्गमस्थावराणां लक्ष्मीनारायणाख्यं मिथुनमनुभवत्यच्युतारान् विहारान् आरोग्यं भूतिमायुः कृतमिह बहुना यद्यदा स्थापदं वः तत्तत्सद्यः समस्तं दिशतु स पुरुषो दिव्यहेत्यक्षवर्ती ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रतन्त्र औषध अस्त्रयत्राणि संवरसंहर मृत्योर्मोदय मोदय ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालावरयुताय सर्वदिक्षोपणहराय कुम्भट् ब्रह्मणे वरं ज्योतिषे ॐ ब्रह्महत्रारहं फट् स्वाहा यस्मिन् विन्यस्य भारं विजयिनि जगतां जङ्गमस्थावराणां लक्ष्मीनारायणाख्यं मिथुनमनुभवति अत्युदारान् विहारान् आरोग्यं भूतिमायुः कृतमिह बहुना यद्यदा स्थापनं वः तत्तत्सद्यः समस्तं दिशतु स पुरुषः दिव्यहेत्यक्षवर्ती ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रतन्त्र औषध अस्त्रशस्त्राणि संवरसंहर मृत्योर्मोदय मोदय ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालावरयुताय सर्वदिक्षोपणहराय कुम्भट् ब्रह्मणे वरं ज्योतिषे ॐ ब्रह्महत्रारहं फट् स्वाहा पद्यानां तत्त्वविद्याद्युमणिगिरिसवीध्यङ्कसङ्ख्याधराणाम् अर्चिष्वङ्गेषु नेम्याधिषु च परमतः पुंसि षड्विंशतेश्च सङ्घैः सौदर्शनम् यः पठति कृतमिदं पूरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्य लक्ष्मी ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रतन्त्र औषध अस्त्रशस्त्राणि संवरसंहर मृत्योर्मोदय मोदय ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालावरयुताय सर्वदिक्षोपणहराय कुम्भट् ब्रह्मणे वरं ज्योतिषे ॐ ब्रह्महत्रारहं फट् स्वाहा ज्ञानां तत्त्वविद्याद्युमणिगिरिसवीध्यङ्कसङ्ख्याधराणाम् अर्चिष्वङ्गेरुनेम्याधिषु च परमतः पुंसि षड्विंशतेश्च सङ्घैः सौदर्शनम् यः पठति कृतमिदं पूरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्य लक्ष्मी ॐ
ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्र यत्र तन्त्र औषध अस्त्र यत्राणि जम्बर जम्बर मृत्योर्मोचय मोचय ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालावलयुताय सर्वशिक्षोभनहराय हुं फट् ब्रह्मणे वरं ज्योतिषे ॐ ब्रह्महस्रारहं फट् स्वाहा विज्ञप्तिकरामयस्य चकारचक्रे जगतिं निवृत्तये समाश्रये हम्बरपूरणीं यस्तं पूरनारायण नामकं मुनिं ॐ भूस्वाहा नयनं ॐ भवस्वाहा वायुवैनं ॐ भवस्वाहा सूर्याय इदम् ॐ भूर्भवस्वाहा प्रजापतय इदम् अनवदेन्ममक्तुष्टाः सरस्वतीन्ममक्तुष्टाः देवसवितः प्रासावीः